श्रीशनिकवचं श्रीब्रह्मोवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासाम्बै वस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासाम्बै वस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं
कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरो ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु
भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा
स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता
कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरो ममान्तकः पातु यमो जानुयुगं तथा
पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्था दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिकवचं श्रीशनैश्चरार्पणमस्तु। ॐ श्रीशनैश्चराय नमः।